जनादनो देव रघुनंदना द्वापारे श्रीपाद श्रीवल्लभा एक अत्यंत प्रभावी श्री स्तोत्र सर्व हे प्रभावी स्तोत्र पाठ करून रोज ठेवावे या स्तोत्राचे पठणाने सर्वप्रकारच्या बाधा पुरुषार्थ प्राप्तीसाठी हे ए अत्यंत प्रभावी दत्तस्तोत्र दत्तस्तोत्र अत्रिपुत्रो महातेजा दत्तात्रेयो महामुनिः तस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते मुण्डनं कौपिनं भस्मं योगपट्टं च धारयन् शैली शृङ्गे तथा मुद्रा दण्डपात्रजिनासनम् जिनासनं। पञ्च आधारीं कण्ठमाला च पादुकां कर्णकुण्डलधारी च सिद्धो हि भ्रमते महिम् दत्तात्रेयो महादेवो विष्णुरूपो महेश्वरः स्मरणात् सर्वपापानि नश्यन्ते नात्र संशयः पूरनिवासी च देवो दत्तात्रेयो यो मुनिः नित्यस्नानं प्रकुरुते भागिरथ्यां दिने दिने दत्तात्रेयो हरि साक्षात् वसन्ते सय्यपर्वते भक्तानां वरदो नित्यं सह देवाश्चितितं मयां नागहारं धरो देवों मुकुटादिसमन्वितां पुष्पमालाधरो देवो सह देवो वरदो मम आत्रिजो देवदेवेशो मातृलिङ्गधरप्रभुं सर्वसौभाग्ययुक्तश्च भक्तानां वरदः सदा इति श्रीदत्तात्रेयस्तोत्रम् सम्पूर्णम् श्रीगुरुदेवदत्